श्रीमद् भगवद गीता अध्याय 5 श्लोक 8 नैव किंचित करोमीति युक्तो मन्येत तद्भवेत् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्वन् गच्छन् स्वपन् श्वसन् अन्वय न एव किंचित करोमि इति युक्तमन्यत् ततद्भवेत् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्वन् गच्छन् स्वपन् श्वसन्। ભાષાંતર તત્વને જાણનારો સાંખ્ય યોગી તો જોતો, સાંભળતો, સ્પર્શ કરતો, સૂંઘતો, જમતો, ચાલતો, ઊંઘતો, શ્વાસ લેતો, બોલતો, ત્યાગતો, ગ્રહણ કરતો તેમજ આંખો ઉગાડતો કે મીચતો હોવો જોઈએ।